श्रीवेङ्कटेश्वरऋद्धिस्तवः। श्रीमन्वृषभशैलेशवर्धतां विजयी भवान्। दिव्यं त्वदीयमैश्वर्यं निर्मर्यादं विजृम्भतां। देवी भूषायुधैर्नित्यैर्मुक्तैर्मोक्षैकलक्षणैः सत्त्वोत्तरैस्त्वदीयैश्च सङ्गस्तात्सरसस्तव। प्राकारगोपुरवरप्रासादमणिमण्टपाः शालिमुद्गतितालीदीनां शालाशैलकुलोज्ज्वलाः। रत्नकाञ्चनकौसेयाक्षौमक्रमुकशालिकाः शय्यागृहाणि पर्यङ्कावर्याः स्थूलासनानि च। कनत्कनकभृङ्गारा पतत्ग्रहकलाचिकाः छत्रचामरमुख्याश्च सन्तु नित्याः परिच्छदाः। अस्तु निस्तुलमव्यग्रं नित्यमभ्यर्चनं तव। पक्षे पक्षे विवर्धन्तां मासि मासि महोत्सवाः। मणिकाञ्चनचित्राणि भूषणान्यम्बराणि च। काश्मीरसारकस्तूरी कर्पूराद्यनुलेपनम्। कोमलानि च दामानि कुसुमैः सौरभोत्करैः। धूपाः कर्पूरदीपाश्च सन्तु सन्ततमेव ते। नृत्तगीतयुतं वाद्यं नित्यमत्र विवर्धताम्। श्रोत्रेषु सुधाधाराः कल्पन्तां काहलीस्वनाः। कन्दमूलफलोदग्रं काले काले चतुर्विधं। सूपापूपघृतक्षीरा शर्करा सहितं हविः। घनसारशिलोदग्रैः क्रमुकाष्ठदलैः सह। विमलानि च ताम्बूलीदलानि स्वीकुरु प्रभो। प्रीतिभीतियुतो भूयाद्भूयान् परिजनस्तव। भक्तिमन्तो भजन्तु त्वां पौराजानपदास्तथा। धरणीधनरत्नानि वितरन्तु चिरं तव। कैङ्कर्यमखिलं सर्वे कुर्वन्तु क्षोणिपालकाः। प्रेमदिग्धदृशस्त्वैरं प्रेक्षमाणास्त्वदाननं। महान्तः सन्ततं सन्तो मङ्गलानि प्रयुञ्जताम्। एवमेव भवेन्नित्यं पालयन् कुशली भवान्। मामहीरमण श्रीमान् वर्धतामभिवर्धताम्। पत्युः प्रत्यहमित्तं यः प्रार्थयेत समुच्छ्रयम्। प्रसादसुमुखः श्रीमान् पश्यत्येनं परः पुमान्। इति ऋद्धिस्तवः सम्पूर्णम्।